ধর্মপদের গাতা পালি কণ্ঠে এম প্রজ্ঞা মিত্র 13 মনোপুভঙ্গমাধম মানসে মনোময় मनसे पदोट्टेन वसति वः करोति वा ततो न दुःखमानन्ति चखं वः बहुतो पदा मनोपुभङ्गमाधम मानसे मनोमय मनसे प्रसन्नेन वसति वः करोति वा ततो न सुखमानन्ति स वः अनपायिनी अकुहासीमं अवादिमा आजिनिमहासिमे या सतं फनाहन्ति वेरन्ते सहन सहमति अकुहासीमं अवादिमा आजिनिमहासमे या सतं फनायन्ति वेरन्ते सोपसमति नहि भेराना बेहरानी सम्मदिदः कुदसना आबेरन समन्ति एष धम्मः सनातनो परे च न विजयन्ति मायामेताय ममसे या सा तथा विजयन्ति तत् सम्मन्ति मेधगा अनेक सावकः सावा यवतः परदेह सति अप्रेतो दमशाचेन न सवः कसवमराहति असरे सरमहतेन सारे सहाय सदस्यनो ते सरहम् अधिगच्छन्ति निःशङ्कपगोचरा सरंसः सरतो यतो वा असरंसः यसरतो ते सरम् अधिगच्छन्ति सम्मसङ्कपगोचरा यतः गारान्दुच्चाना बोण्डे सहमति विज्झति एवं अभवीतचित्तः रागो सहमति विज्झति यतः घराशुचाना बोडेन सहमति विज्झति एवं सुभवितचित्तः
रागो न समाते विज्झते इद्दः शुच्यते पेशशुच्यते पापकारी युवयात्त शुच्यते सोशोच्यते सोबियति दिस्वाकः महाकिलाट्टमहत्थनो इद्दः मोदते प्रेच्छमोदते कातापुह्यः युवयात्तमोदते सोमोदति स्वप्नमोदति दिस्वकः महाविशद्यमहत्थनो इद्दः तपति पेशतः पहाति पापकारी युवयात्ततः पति पापा में कथन्ते तः पाति बियोतः पाति दुःखाति इन्द्रः नन्दते पेशनन्दते कातपुह्यः युवयात्तनन्दते पुया में कथं ते नन्दति बियो नन्दति सुगते घतो अपमादयमतं पाधा पमादो मञ्चनो फदा अपमथनमियन्ति एपमहतः यतः मता एतः विसिता यथा आपदं मे पंडिता अपमाधोपमोधन्ति आर्यः नहङ्गोचरेरता ते जयानो सताते खा निचन्दहलः परखमा पुसन्ते दीरानिबाणः यगो के महानोत्थरा उठानेन पमादेन सायमेन धमेन च दीपङ्कैरातमेदाभिः यङो नविकीढति पन्दनः सफलं चेथा दुराकं दुर्निभरया ओजं करोति मेधाभिः उसुगारोवाते जना दुन्नेगः सालहानो यातकामहानिपाथिनो सिद्धं सह धमतो साधु चिन्तं दहन्तः सुखभः सुदहासनं सुनिपुना यातकामहानिपातिना चित्तः रखाय मेधाभिः चित्तं गुहतः सुखभः दुरहागामं एकासहारा आसिरिरः गुहासया एसितः सयमा सन्ति
मुखतो मरवर्धना अचिरहं वथयं कायं पाठविह्यः दिशाति चन्दो आपात्ता विह्यानो निरतं वा काले घरा नतः माता पिता काया आया वह सयाथका सम्मापनीत चित्ता सियासोनहं ततो खरे नः परेशा विलोमानि न परेशः कथं कथा आत्तनो वः अपकायः कथनि अकथानि च यथापि पुष्पसमाराहिरा मानः गुणे बहु एवं जतेन मांचेन कथं वहं कुशलः बहु दीर्घः जगरातुरथि दीर्घसन्तः सयोजना दीर्घो भलानं संसारो सद्धम्महं अभिजानत पुत्रः माथे धनमहथि एते वहलोः वियथि अत्तहि अत्थनो नतिः कुतो पुत्रः कुतो धना नतः कमं कथं साधो यं कतः अनुथपते यासः यासमो करोदः विपकहं पटिसेभते तंसः कमं कथं साधो यं कतः ननुथपते यासः पथितो सुमानो विपकहं पटिसेभते उवहाधाय अनुशासाय आसंवहसः निभारये सातः हि सोऽपियोति आसतं होति अप्यो धम्मः पीठे सुखं सेति विपसन्नः ससेतसा आर्यपमदेति धम्मे सादरः महति पण्डितो सन्तः तस्समनं होति सन्तवः सह सखं मंसा सम्मायाय विमुक्तः उपसन्तः सतः धिनो अविवाहाधानशीलः च नीचवोण्डः पच्छयिनो सत्थरो धर्मवदन्ति आयुवन्नः सुखं फलम् यो सः वाससतं जीव्या दुःशिलो
समाहितो एकः जीवितं संयुः शीलवन्तः सजायिनो यो सहवासा सतं जीभिः दुःखयो समाहितो एकः जीवितं संयुः पायवन्तः सजायिनो यो सहवासा सतं जीभिः कोशितो हीनभीर्यो एकः जीवितं संयुः वीर्यमहारवथनो यो सहवासा सतं जीभिः अपसामथं पदा एकः जीवितं संयुः पश्यतो यमतं पदा यो सहवासा सतं जीभिः अपसं धम्ममुत्थमा एकः जीवितं संयुः पश्यतो धम्ममुत्थमा अविरता कल्याणे पापचित्तं निवारय दन्दः करतो पुण्यं पापस्मिः रमते भनो पवंसे पुरुषो काया नातं कैरः पुनः पुनः नाथं मिहि छन्दं कैरतः दुःखपापः सौच्छयो पुयांसे पुरुषो काया कैरते नः पुनः पुनः तम्मः छन्दं कैरतः सुखपुण्यः सौच्छयो सुखः कमानि भूतानि यो दण्डेन विंशति अत्थनो सुखमांसानो पैससो नः लभते सुखम् सुखः कमानि भूतानि यो दण्डेन विंशति अत्थनो सुखमांसानो पैससो नः लभते सुखम् यतः दण्डेन गोपालो गावो पञ्चन्ति गोचरा एवं झरासमसोऽसः आयुं पञ्चन्ति पाणिना कुनः सखिमानन्दा नीच पञ्चहालिति सति अन्धकारेण योनान्धः पदिपहनः भवेशत अनेक जाति संसारा संधविषहानिभिषा गाः कराखं घवे संतो दुःख जहति पुनः पुनः गः कराखंडितोऽसि पुनः गेहः
कहसे संबते पासुका भगा गह कोटः विसंकिता विसहंकारं गतं चेता तन्नहनः खयमज्झगा अतहि अथनुनाथो कोहि नहतो परस्या अतनवः सदाथेना नाथ लहबते दुर्लभा उठिते नापमजेया धम्म सुसहरितं सरे धम्म सरे सुखं सेति अस्मिन् लोके परमीच्छा धम्मः सारेषु चरिता नाथ दुःचरितं सरे धम्मः सारे सुखं सेति अस्मिन् लोके परमीच्छा किच्छु मनसा पठिलाभ किच्छ मञ्चः न जीविता किच्छ सद्धम्म सहवाना किच्छ बुद्धः नमोऽभवतु सम्भः पपासाय कराना कोसलः सहायोपसम्पदा सचेतः पर्योदपाना एथं बुद्धानुशासना कान्ते परमतपोतिथिका निब्बाना परमं वदन्ति बुद्धा नाहि पवाचितो वा परोपगतिः समनोहति परमं विहटायन्तो अनुपवादो अनुपघातो पातिमुखः ससंहरो मातायता सवतस्मि पन्थं सह शयनसना आदिः सितोषयाहो एथं बुद्धानुशासना दुर्लभो पुरुषो जहायो नासो सहबहत झयति यत्तसो झयतो धीरो तंखोलः सुखमेधति सुखो बुद्धानामुपाधो सुखशब्दः मदिशना सुखः सङ्गस्य सहमाज्ञा समगहनं तपोसुखो नाति रागो समोवाघ्या नाति दोषो समखाली नाति खन्धा समं दुःखः नाति शान्तिः परं सुखम् जिगोचः परमारोघा शङ्करः परमाधुःखा यत्थं यतो यथा भूतं
Nibbanaṃ paramam sukhaṃ Arugaha paramalabhaṃ Santutitaṃ paramam dhanam Vipassaṃ paramayati Nibbanaṃ paramam sukhaṃ Piyato jayato sokho Piyato jayati bhaya Piyato vipamuto saha Nati soko koto bhaya Premato jayato soko Premato jayati bhaya Premato vipamuto saha Nati soko koto bhaya Rathiyaha jayata soko Rathiyaha jayati bhaya Rathiya vipamuto saha Nati soko koto bhaya Kamato jayate soko Kamato jayati bhaya Kamato vipamuto saha Nati soko koto bhaya Tannayaha jayata soko Tannayaha jayatu bhaya Tannayaha vipamuto saha Nati soko koto bhaya Silaha dasana sampano Dhammataha satsavedina Atthano kammako bhana Tanchano kuroto priyam Nathena yariya hoti Yana pahanaha nahinsati Ahimsa sapapanana Ariyahoti pavochati Mataraham pitaram hantva Rajano duyetsakati Rataham sanusaraham taha Anigote vamano Mataraham pitaraham tva Rajano duyesakati Nyataham anigahoti Anigote vamano Tinaha dusane kehtane Raga dosahayam bhaja Tasmahi vitharage soam Denang hote mahaphala Tinaha dusane kehtane Dosa dosahayam bhaja Tasmahi bitha dose soam Denang hote mahaphala Tinaha dusane kehtane Mohdosahayam bhaja
तस्महि वित्तमोहेषु दिनं होति महाफलम् तेनः दुसाने कहतानि ईसाधु सहायं भजा तस्महि विगतेषु दिनं होति महाफलम् सकुनः संवरो साधो साधु सुतेन संहरो घनेन संहरो साधु साधु जिह्वाय संहरो कयेन संवरो साधु साधु सहाय संहरो मनसः संहरो साधु साधु संपात संहरो धम्मः रामो धम्मरतो धम्मनो विचिन्त्य धम्मानुसारं भिक्खुः सद्धम्मं अभिजानत मधुमहामयन्ति बालो यावपापः न पश्यति यादसः पश्यति पापः अथवालः दुःखनिगच्छन्ति न हि पापं कथं कामा शाञ्झङ्कीरवमुच्छति दहतः वनमहयन्ति वसन्नेव पावको एवः देवाय नाताय यातवालः सजायति हन्ति वलस्य शुकस्य मुन्धमः सह विपथया मसे मासे कुसङ्गेन वालो भुजति भोजना नासो संकात धम्मानः कालंः गहति सोनसे नतः कम्मं कथं साधो एयं कहतोऽनुतपते यासः सुमुखरोधः विपकः पटिसेवते तञ्चः कम्मं कथं साधो एयं कहतोऽनुतपते यासः पतितो सोमानो विपकः पटिसेवते चरहान्ति बालो धूमेधा आमितेन वयत्थना करान्तो पापकं क्षमा यं होति कटुफलम् यो भालो मयन्ति बाला पंडितो बपितेन सो भालो च पंडितः मानीय सह व्यवहारोच्छति यवः जीवं सेवहालो पंडितः परिपोषति
नासो धम्मं विजनाति धम्बिसुपहारसंयता शरांसेन दिगच्छेय सेयसहदिः समर्थनो एकः चर्यं दहलाः करियनहतिः वलोसः पुत्रः माथे धनमहथे एते वहलो वियति अत्तहि अत्तनो नति कुतो बहुतो कुतो धनम् इन्दः मोदति पेशमोदति कातपुण्यः युवयात्थमोदति सोमोदति सोपमोदति दिस्वकर्मः विशद्महत्थनो इद्धः तपति पेशतः पाति पापकहरिः युभयात्ततः पति पापं मे कथं तेतः पाति वियुतः पाति दुःखते इन्दः नन्दति पेशनन्दति कातपुण्यः युवयात्तनन्दति पुण्यं मे कथं ते नन्दति वियुनन्दति सुगतिः गतो यथा घरां दुर्जना बुद्धिसहमति विज्झते एवं अववीतचित्तः रागसहमति विज्झते इतः घराशुचना बुद्धिनः सहमति विज्झते एवं सुभवीतचित्तः रागुणः सहमति विज्झते इन्दः शुचति पेशचो सहति पापकहरिः युभयात्तशुचति शुचति सोऽभियति दिस्वकर्मः किलाट्टमहत्थनो असरेः सरमहतेनो सरे सहाय सधस्यनो तिसरम् अधिगच्छन्ति मिश्रशङ्कः पगोचरम् सरंसः सरतो यतो वा आसरंसः यसरतो ते सरम् अधिगच्छन्ति सम्मशङ्कः पगोचरम् सुबनुः पासहस्य विहरन्तः देशो असम्भूता भोजनः मिश्रयमथायो कुसितः हि न विधिया तं पश्यति महारोवातो रुक्षं वहतु फलम् अशोभानोपहसहस्य विहरन्तः इन्द्रियेषु असम्भूता भोजनमिश्रमहतायो
Saddhang Harahata Vihiriya Tang Behena Pasati Maharovatu Selavahang Pabbahatam Uvahadhaya Anusahasahaya Asambhasaha Nibharaya Satang hi sopiyoti Asatang hoti apiyam Dhammaha piti sukhang seheti Vipassanaha sasithasa Arya pamuditi dhamme Sadharaha mahati pandhitam Abhivahadana sihilahasa Nichavundaha pachayino Sattaro dhamma vadanti Ayuvannaha sukhang bharam Sukha khamani bhutani Iyodandehena binsati Atthano sukhamamsano Pesa suhnaha lavati sukham Sukha khamani bhutani Iyodandehena hinsati Atthano sukhamamsano Pesa suhnaha lavati sukham Choho manosa patilabha Kicha mansahano jivita Kicha sandhamha sahavana Kicha buddhana uphada Sambha babasaya karahana Kosalang sahayupasampada Shachitaha paryodapana Etham buddhano sahasana Mahapihe samagachi Apihi kudasana Piyanah adasana dukkam Apihi yahana sadhasanam Piyataha jayata sokha Piyataha jayate bhaya Piyataha vipamoto saha Nati saha koto bhaya Pemataha jayata sokha Pemataha jayate bhaya Pemataha vipamoto saha Nati saha koto bhaya Rathiyaha jayata sokha Rathiyaha jayate bhaya Rathiyaha vipamoto saha Nati saha koto bhaya Kamato jayata sokha Kamato jayate bhaya Kamato vipamoto saha Nati saha koto bhaya
तन्नयः जयतो सुखो तन्नयः जयतो भयम् तन्नयः विप्रमुक्तो सः नति सुखो कुतो भयम् शिलः दशना सम्पन्नो धम्मतः सत्सविधिना अत्थनो कर्मकुभाना तञ्जहनो कुरुतो प्रियम् धम्मः रामो धम्मरथो धम्मः न विचिन्त्य धम्मः अनुसारं विकुर्वन् सद्धम्मः परिहरति अनेकजाते संसारा सन्दविषः निविषा गाः करेखं भविष्यन्तो दुःखजहति पुनः पुनः गः करखादितोऽस्याय पुनगेहानकहसे संबते पासुकः गः गः कोटः विसङ्खितम् विसहङ्कारं कथञ्चित्थं तन्नहनः कयमज्झगः उत्थितेन पमजेय धम्मसु सहरितं सरे धम्मसारि सुखं सेति अस्मिन् लोके परमेच्छम् धम्मः सारेषु चारितं नाथ दुःचरितं सरे धम्मः सारि सुखं सेति अस्मिन् लोके परमेच्छम् अन्धः ओथोऽयं लोके तानु किन्तः विपश्यति सकुन्दो जलमुत्तावः आपसंगहाय गहसन्ति संवह पवसाय कराना कोसलं सहायोपसंपदा सचित्तः पर्योदपानः एतं बुन्दानुशासनम् दिशो दिशयन्तः कार्यविरहः वभेदिना मिच्छः पनीतचित्ता पापियो नः ततो करेन् दुरहाघामाङ्कासहारा आसिरीरः गुहसः ये चित्तं संयमं सन्ति मुखतो मनवधनम् अपहामथोपमतेषु सुत्तेषु बहुजाघरो आवहलसंवासिंगासु हित्वयहति सुमेधसु अपहामधेन महगहा देवनः सेन्ततं भतो
अपहामाधं पशयन्ति पामदो गरोहितो सदा अपहामाधो रथो भिक्षुआ पामदो वयदस्यवा सायो जननुतोलां दाहगिवगच्छन्ति अपहामादो पमरहदो भिक्षुपहमहदो भयदिशिवा अवपः परिहरणाय निब्बनः सह वसन्ति को भरिः झवतले किथो उखमुखः तुयुभतो परिपन्दितं चित्तानः मारदायुं पहाथवे अनाटवितसितहंस सन्दमः विझनतो परिपल्लपसन्धस पयनः परिपूढति अनहावास सुतस सितसहयन भाहेतसो पुण्यः पापहीनसः नतिजः गहरतो भयम् कुन्तोः पामं कयामि भिन्दिते वः नघरूपमा चित्तः मीतं तपितो वः योधितः मारपयः धनु जितः सरकवः अनिवेशः नुसीयम् असिरः वतयङ्कायो पाठभियः दिशति चन्दो अपात्तभियानो रतं वः कलिघरम् न परिसा विलोमहान्याय न परिसः कतं खता अथनो वहायपकहया कथनिः कथानि च यतहापि भूमरोपोफां वर्णगन्धः हेठ्या पनति रसमाधाय एवं गहामि मुनीश्वरम् छन्दनं तगरं बहापि उप्फलत्तवासकी एतेषां गन्धजातानां शिलगन्धो अनोत्थरो अपहामतो अयं गन्धो यायः तगरछन्दिने यो सः शिलवातगन्धो वाति देवेशयोत्थमो तेषां सम्पन्नशीलानां आपमहदः विहरण समादयः विमुत्थान मारमः गहन विधन्ते यतः संकारधम्मः उज्जितिः महास्वि महापते
पादुमहं तथा जहान्ते शुचिगन्धं मनः रूपम् स्वरांसिः नदिगच्छेयं सदिशः महत्तानो एकचर्यं दानः कैरनहति वलोसः पुतः मथे धनमहति इति वहलो बियोइति अत्तहि अत्तनो नति कुतो धनम् नतः खमं कतं साधुम् इयं कत्वः अनुथपति